नमस्ते सर्वेभ्यः। भगिनी श्रूयते वा? नमस्ते भगिनी, श्रूयते। धन्यवादः। श्री गणेशाय नमः, गुरवे नमः। पुनरपि सर्वेषाम् एकवारं स्वागतम्। इतोपि जनाः आगच्छन्तः सन्ति, 45 दृश्यन्ते। दिने दिने प्रायः संख्या क्षीयमाणा वर्तते। अस्तु, वयम् अग्रे सरामः। 80 श्लोकपर्यन्तं पठितवन्तः ह्यः गतकक्षायां। लालयेत् 5 वर्षाणि 10 वर्षाणि ताडयेत् प्राप्ते तु 16 वर्षे पुत्रं मित्रवदाचरेत् इति पर्यन्तं दृष्टम्। इदानीम् अग्रे गच्छामः। अद्यतनः प्रथमः श्लोकः किञ्चित् दीर्घः अस्ति। श्लोकः अस्ति 81तमः श्लोकः। वह्निस्तस्य जलायते जलनिधिः कुल्यायते तत्क्षणात् मेरुः स्वल्पशिलायते मृगपतिः सद्यः कुरङ्गायते व्यालो माल्यगुणायते विशरसः पीयूषवर्षायते यस्याङ्गेऽखिललोकवल्लभतमं शीलं समुन्मीलति। यस्य अत्र विशेषतः तात्पर्यम् अन्तिमपादः, श्लोकस्य चतुर्थः पादः अस्ति। यस्य अंगे अखिल लोकवल्लभतमं शीलं समुन्मीलति तस्य किं किं भवति इति अस्मिन् श्लोके विवरितं वर्तते। आदौ पदविभागं पश्यामः। वह्निः तस्य वह्निस्तस्य। वह्निः इत्युक्ते अग्निः। वह्निः तस्य जलायते जलनिधिः कुल्यायते तत्क्षणात् मेरुः स्वल्पशिलायते मृगपतिः सद्यः कुरङ्गायते व्यालः माल्यगुणायते विशरसः पीयूषवर्षायते यस्य अंगे यस्याङ्गे इति सन्धिः। यस्य अंगे अखिल लोकवल्लभतमम्, अंगेऽखिल लोकवल्लभतमम् इति सन्धिः। यस्य अंगे अखिल लोकवल्लभतमं शीलं समुन्मीलति। पुनरपि अत्र पदविभागः पुनरपि एकवारं पठामः, यतः बहूनि पदानि वर्तन्ते। वह्निः तस्य जलायते जलनिधिः कुल्यायते तत् क्षणात् मेरुः स्वल्पशिलायते मृगपतिः सद्यः कुरङ्गायते व्यालः माल्यगुणायते विशरसः पीयूषवर्षायते यस्य अंगे अखिल लोकवल्लभतमम् इति एकं पदं शीलं समुन्मीलति। अत्र कठिनपदार्थाः दत्ताः सन्ति। वह्निः इत्युक्ते अग्निः, जलनिधिः समुद्रः, निधिः इत्युक्ते आकरः, यत्र बहु जलं भवति स समुद्रः इति वयं कथयामः। जलनिधिः वारिधिः इति। स्वल्पशिला इत्युक्ते लघुशिला, शिलाखण्डः स्वल्पशिला इति। व्यालः सर्पः, पीयूषम् अमृतम्। प्रायः अन्ये सर्वे शब्दाः अत्र ज्ञाताः इति मत्वा न लिखिताः। न ज्ञायते चेत् इदानीं पठिष्यामः। वल्लभः इति प्रियः, स्नेहितः इति वक्तुं शक्यते। आदवेव उक्तं श्लोकस्य चतुर्थे पादे यस्य अंगे, यस्य शरीरे इत्यर्थः। यस्य शरीरे इत्यर्थः। अंगे अथवा सर्व शरीरस्य सर्वावयवेषु इत्यपि वक्तुं शक्यते। यस्य अंगे अखिल लोकवल्लभतमं शीलं, तन्नाम यस्य शरीरे अथवा यस्य मनुष्यस्य शीलं, तन्नाम स्वभावः। तस्य स्वभावः कथं भवति इत्युक्ते अखिल लोकः इत्युक्ते सर्वे जनाः इत्यर्थः। अत्र लोकः इत्युक्ते
प्रपञ्चः इत्यपि अर्थः भवति, जनः इत्यपि। सर्वेषामपि सः प्रियतमः, स्नेहं करोति, स्निह्यति, स्निह्यति इति क्रियापदं वर्तते। अखिललोकवल्लभतमं शीलं, तस्य तादृशं शीलमस्ति, तन्नाम स्वभावः अस्ति। सर्वे लोकाः, सर्वे जनाः तम् इच्छन्ति, तं प्रीणन्ति। अतः यस्य अंगे अथवा यस्य शरीरे अथवा यस्य जनस्य अखिललोकवल्लभतमं, तमम् इत्युक्ते अत्यन्तं, यथा तम प्रत्ययः तत्रैव उपयुज्यते, अत्यन्तं प्रियं भवति, तादृशशीलं यस्य अस्ति तस्य, यस्य शीलं समुन्मीलति, यस्य अंगे एतादृशशीलं समुन्मीलति इत्युक्ते उद्गच्छति अथवा अस्ति इत्येव, तत्र उद्भवति। तात्पर्यं समुपसर्गः उत्तुपसर्गः मीलति, मिलति इति, समुन्मीलति। तस्य किं किं भवति, वह्निः तस्य इति। अतः यस्य तस्य इति एवं युगलपदं, यस्य अंगे एतादृश स्वभावः अस्ति तस्य वह्निः जलायते। कुत्रचित् तस्य क्लेशः अभवत्, वह्निः अग्नौ सः तत्र कष्टम् अनुभवन् अस्ति इत्युक्ते, यादृशः जनः लोकस्य एव प्रियः अस्ति, तादृश स्वभावः यस्य अस्ति तस्य वह्निः अपि जलमिव आचरति, तत्क्षणं जलायते। अतः तस्य वह्निना क्लेशः न भवति एतादृश जनस्य इत्यर्थः। वह्निः तस्य जलायते, वह्निः इव न भवति, जलमिव भवति। जलं चेत् क्लेशः नास्ति, वह्निः चेत् दग्धाः भवामः। जलायते। अपि च जलनिधिः कुल्यायते, कुत्रचित् महान् दुस्तरः, दुस्तरः इत्युक्ते तरीतुम् अशक्यः महान् समुद्रः वर्तते, तस्य जलनिधिः अपि महान् समुद्रः अपि तरीतुं तत्र तरणं कर्तुम् अशक्यम् इति नास्ति। अनुक्षणं किं भवति, तस्य स्वभावात् आकृष्टेन किं भवति, जलनिधिः समुद्रः अपि कुल्या भवति। कुल्या इत्युक्ते लघु नदी, यद्वयं गृहस्य पुरतः चरण्डी मोरी इति वदामः, तत् सर्वं कुल्या एव भवति। अथवा वाटिकासु, कदलीवाटिका, पूगवाटिकासु लघु लघु कुल्याः भवन्ति जलनिर्गमनाय, जलप्रसारणाय, सा कुल्या इत्युच्यते, अत्यन्तं लघ्वी भवति। एवं जलनिधिः अपि कुल्यायते। अतः यः पुण्यवान् अस्ति, यः उत्तमः जनः अस्ति, तादृश स्वभावयुक्तस्य एवं भवति इति। जलनिधिः कुल्यायते। वयं तत्र कृष्णस्य कथायां पठामः, यदा वसुदेवः कृष्णं गोकुलं नयति मध्यरात्रे, कथां वयं सर्वे जानीमः। तत्र कंसः कारागारे सर्वान् आरक्षकान् योजितवान् अस्ति, कुत्रापि न गच्छेत् सः शिशुः इति। किन्तु मध्यरात्रे यदा वसुदेवः एतं मित्रस्य गोपस्य समीपे त्यजामि इति यदा सः निर्गच्छति, अन्धकारसमयः, तदा तत्र यमुना स्वयं तस्य मार्गं त्यजति। यदा सा कथम् अहं तरामि इदानीं शिशुं गृहीत्वा इति यदा चिन्तयति, तदा स्वयं सा नदी तस्य मार्गं त्यजति। तन्नाम किमर्थमेतद् उक्तम् इत्युक्ते, जलनिधिः कुल्यायते, महान् समुद्रः अपि तस्य मनुष्यस्य तस्मिन् समये कुल्या एव भवति। एकं तु सः महान्तं समुद्रं तरीतुमपि समर्थः भवेत्, अथवा नदी एव कुल्या भवेत्, आहत्य तस्य जनस्य क्लेशः वा कष्टं न स्यात्, न भवति इति। जलनिधिः कुल्यायते, कुल्या इव भवति, स्त्रीलिङ्गं कुल्या इति। लघु, अत्यन्तं लघु इति नदी इति वक्तुं शक्नुमः। वस्तुतः नदी इत्यपि वक्तुं न शक्यते, अत्यन्तं लघु भवति एषा कुल्या। तत्क्षणात् जलनिधिः कुल्यायते। अपि च मेरुपर्वतः, मेरुः महान् अस्ति, वयं तद् किञ्चिदपि कम्पनमपि कर्तुं न शक्नुमः। तादृश मेरुः अपि तस्य स्वल्पशिलायते। एतत् सर्वमपि यस्य इत्यस्य इत्यत्र अन्वयः, यस्य तस्य इति। मेरुपर्वतः अपि स्वल्पशिलायते इत्युक्ते लघुशिला, लघुशिला इव
तस्य भवति। अथवा कदाचित् महान् शिलाखण्डः अस्ति, कुत्रचित् पार्श्वे स्थापनीयम्, अग्रे गन्तव्यं न शक्यते इत्युक्ते तस्य तदा लघुशिला इव सः भवति मेरुः। अपि च मृगपतिः, वनराजः मृगपतिः, मृगाणां पतिः, सः सद्यः तत्क्षणं कुरङ्गायते। कुरङ्गः सः प्राणी किमपि क्लेशं न जनयति, भीतिं न जनयति, अतः कुरङ्गः इव भवति। मृगपतिः कुरङ्गायते। व्यालः माल्यगुणायते। व्यालः व्यालः इत्युक्ते सर्पः। सर्पः किं? सर्पस्य स्वभावः दंशनमेव। क्षीरं दुग्धं दीयते चेदपि स तु विषमेव वमते। एतादृश विषयाः पूर्वं आगताः श्लोकेषु। एवं सर्पस्य स्वभावः। एवं व्यालः नाम सर्पः माल्यगुणायते। यदि सर्पः आगच्छति तद् पुष्पाणां माला इव भवति। कदाचित् वयं चलनचित्रेषु कुत्रचित् पश्यामः, एवं सर्पः भवति, कदाचित् अनुक्षणं सा माला इव भवति। तस्य उत्तमगुणैः अथवा तस्य भक्त्या सन्तुष्टः भगवान् एवं वरमपि ददाति। व्यालः माल्यगुणायते। विषरसः पीयूषवर्षायते। पीयूषम् इत्युक्ते अमृतं लिखितमस्ति। पीयूषवर्षम्, अमृतवर्षं। यद्यपि विषरसः अस्ति तद् तस्य पीयूषं भवति। पीयूषवर्षवत् वृष्टिः इव भवति। कस्य इत्युक्ते यस्य अङ्गे अखिललोकवल्लभतमं शीलं समुन्मीलति। यस्य शरीरे अथवा यस्य जनस्य अंगे शरीरे अखिललोकवल्लभ, वल्लभः इत्युक्ते प्रियः, वल्लभः। अखिललोकानामपि सः वल्लभः एव, प्रियः। कस्मै अपि सः न दृश्यति, न ईर्ष्यति, न असूयति, एवं शत्रुतां न दर्शयति। तादृशः सः अजातशत्रुः इति कथ्यते। तादृशस्य वल्लभ, तादृश स्वभावयुतस्य शीलं समुन्मीलति। तादृशशीलम् अथवा स्वभावः यस्य अङ्गे समुन्मीलति, यस्य अङ्गे, यस्य मनुष्यस्य शरीरे अथवा यस्य जनस्य एवमस्ति, उद्गच्छति, तादृशस्य एवम् एते विषयाः। तस्य वह्निः जलायते, जलनिधिः तत्क्षणात् कुल्यायते, मेरुः स्वल्पशिलायते, मृगपतिः सद्यः कुरङ्गायते, व्यालः, अत्र यद्यपि अन्वयः अस्ति, मया अत्रैव श्लोके एव पठायते, पतमं शीलं समुन्मीलति, तस्य वह्निः जलायते, जलनिधिः तत्क्षणात् कुल्यायते, मेरुः स्वल्पशिलायते, मृगपतिः सद्यः कुरङ्गायते, व्यालः माल्यगुणायते, विषरसः पीयूष वर्षायते। एतत् सर्वमपि एतादृशजनस्य एव इति। तत्र भावार्थं पठामः। यः नितरां सर्वलोकप्रियः उत्तम स्वभावयुक्तः च अस्ति, तदेव तत्र लिखितमस्ति अन्तिमपादे। यस्याङ्गे अखिल, अखिलं नाम समग्रम्, अखिल लोकवल्लभतमं शीलं, स्वभावः, तस्य स्वभावः तादृशः, सर्वेपि तम् इच्छन्ति, कस्यापि सः शत्रुः नास्ति, सर्वेपि तं प्रीणन्ति। तादृश सर्वान् इच्छति, तादृश स्वभावः यस्मिन् समुन्मीलति अथवा यस्य अङ्गे समुन्मीलति, उद्गच्छति, तस्य इत्यर्थः। यः नितरां, नितराम् इत्युक्ते अत्यन्तं, बहु इति वक्तुं शक्नुमः। नितराम् इति सुन्दरप्रयोगः। सर्वलोकप्रियः, सर्वलोकप्रियः इत्युक्ते सर्वजनप्रियः, उत्तमस्वभावयुक्तः च अस्ति, तस्य विषये अग्निः जलमिव भवति। अग्निः, अन्यथा अग्नेः स्वभावः दहनमेव, किन्तु तं न दहति, सः अग्निः, स जलमिव भवति। महान् समुद्रः अपि क्षणमात्रेण लघुकुल्यावत् भाति, भविष्यति। मेरुपर्वतः लघुशिला भवति, मेरुः स्वल्पशिलायते इति अस्ति। मृगराजः सिंहः सपदि कुरङ्गः भवति।
सर्पः माला इव भवति। व्यालो माल्यगुणायते इति अस्ति। सर्पः माला इव भवति। विषरसः अमृतं भवति। सज्जनस्य उत्तमस्वभावात् सर्वः अपि लोकः अथवा सर्वः अपि जनः परवशः भवति। परवशः इत्युक्ते अन्याधीनः भवति इत्यर्थः। उत्तमस्वभावात् सः अन्यान् सर्वान् जेतुं शक्नोति। अस्माकम् उत्तमस्वभावेन वयं जेतुं शक्नुमः इत्येव अत्र तात्पर्यम्। अतः एतादृश स्वभावयुक्तस्य जनस्य कुत्रापि भीतिः इति न भवति। सर्वान् प्रीणाति, मम कुतश्चिदपि क्लेशः नास्ति, कुतश्चिदपि भीतिः नास्ति इति सः निरातङ्कं निश्चिन्ततया भवितुम् अर्हति। एवम् उत्तम स्वभावयुतस्य जनस्य विषये अत्र प्रतिपादनम् अस्ति अस्मिन् श्लोके। मन्निस्तस्य जलायते जलनिधिः कुल्यायते तत्क्षणात् मेरुः स्वल्पशिलायते मृगपतिः सद्यः कुरंगायते व्यालो माल्यगुणायते विचरसः पीयूषवर्षायते यस्यांगेऽखिल लोकवल्लभतमं शीलं समुन्मीलति। पूर्वमपि कदाचित् गरुडायते इत्यादिकम् आगतमासीत् श्लोके। एवं गरुडः इव आचरति इति इत्यर्थे एतादृश प्रयोगः। वर्षायते कुरंगायते, कुरंगः इव आचरति इत्यर्थे। इदानीम् अग्रिम श्लोकं गच्छामः। द्व्यशीतितमः श्लोकः। विद्यातीर्थे जगति विबुधा साधवः सत्यतीर्थे गंगातीर्थे मलिनमनसो योगिनो ध्यानतीर्थे धारातीर्थे धरणिपतयो दानतीर्थे धनाढ्याः लज्जातीर्थे कुलयुवतयः पातकं क्षालयन्ते। के स्वस्य पातकम् इत्युक्ते पापम् इत्यर्थः। पातकं क्षालयन्ति, स्वच्छीकुर्वन्ति। वयं मनुष्याः बहुविध पापानि कुर्मः। पापमिति नपुंसकलिङ्गं। पापानि कुर्मः। स्वस्य पापं कुत्र क्षालयामः? किमपि मलिनमस्ति चेत् वस्त्रे वा शरीरे वा एवं जलेन क्षालयामः। किन्तु पापस्य क्षालनं कथम् इति। विद्यातीर्थे जगति विबुधाः साधवः सत्यतीर्थे गंगातीर्थे मलिनमनसो योगिनो ध्यानतीर्थे धारातीर्थे धरणिपतयो दानतीर्थे धनाढ्याः लज्जातीर्थे कुलयुवतयः पातकं क्षालयन्ते। अत्र सर्वत्र पदानि विभक्तानि एव सन्ति। कुत्रापि पदविभागः इति नास्ति। विद्यातीर्थे जगति विबुधाः साधवः सत्यतीर्थे गंगातीर्थे मलिनमनसः योगिनः ध्यानतीर्थे धारातीर्थे धरणिपतयः दानतीर्थे धनाढ्याः लज्जातीर्थे कुलयुवतयः पातकं क्षालयन्ते। तत्र कठिनपदार्थे लिखितमस्ति विबुधाः इत्युक्ते पंडिताः। बुधाः विबुधाः सर्वं समानम्। बुधः इत्युक्ते पंडितः इत्येव। विबुधाः अत्र श्लोके विबुधाः इति अस्ति। विबुधाः पंडिताः। तीर्थं क्षम्यताम्, अत्र तीर्थम् इति भवेत्, तीर्थम् अभवत्। तीर्थं दीर्घं तीर्थं पवित्रं स्थानं। तत्र करेक्शन् करिष्यामः। आढ्यः नाम धनिकः, धनाढ्यः इति अस्ति धनिकः। पातकं पापम्। पातकमिति अन्यस्मिन् श्लोके आगच्छति। अहल्या द्रौपदी सीता दारामण्डोदरी तथा पंचकं न स्मरे नित्यं महापातकनाशनं। पातकं पापम् इति तत्र पातकमिति प्रयोगः आगच्छति। पातकम् इत्युक्ते पापम्। इदानीं पश्यामः, अन्वयं पश्यामः। जगति विबुधाः
अत्र विद्यातीर्थे जगति विबुधाः इति जगति विबुधाः विद्यातीर्थे साधवः सत्यतीर्थे मलिनमनसः गंगातीर्थे योगिनः ध्यानतीर्थे धरणिपतयः धारातीर्थे धनाढ्याः दानतीर्थे कुलयुवतयः लज्जातीर्थे स्वस्य इत्यर्थः पातकं क्षालयन्ते के स्वस्य पातकं पापं कुत्र कुत्र क्षालयन्ति के जनाः इति अस्मिन् श्लोके अस्ति जगति नाम प्रपञ्चे विबुधाः पंडिताः ते अत्र सर्वत्र तीर्थं तीर्थम् इति अस्ति तीर्थम् इत्युक्ते पवित्रं पुण्यं तत्र यद्वयं तीर्थमिति पिबामः देवस्य तद् तीर्थजलम् एवमेव तीर्थस्थानानि यथा काशी प्रयाग गंगा एतत् सर्वमस्ति तीर्थस्थानम् इति कथयामः एवं तीर्थं तीर्थम् इत्युक्ते पुण्यस्थानं पवित्रस्थानम् एतेषां कृते अत्र विबुधाः सन्ति साधवः सन्ति मलिनमनसः सन्ति योगिनः सन्ति धरणिपतयः इत्युक्ते राजानः सन्ति धनाढ्याः धनिकाः श्रीमन्तः सन्ति युवतयः सन्ति तेषां तीर्थं स्थानं तीर्थं नाम किम् इत्युक्ते एकैकस्यापि एकैकं तीर्थमस्ति अत्र जगति प्रपञ्चे विबुधानां विद्या एव तीर्थं विबुधाः पंडिताः ते विद्वांसः तेषां विद्या एव तीर्थम् अतः तीर्थं नाम पवित्रं पुण्यं ते तत्रैव रमन्ते विद्या अतः तेषां विद्यातीर्थे स्वपातकं क्षालयन्ति तन्नाम विद्याभ्यासं कुर्वन्ति स्वाध्यायं कुर्वन्ति विद्यार्जनं कुर्वन्ति तदेव तेषां पुण्यकार्यं विद्यातीर्थम् अतः विबुधाः विद्यातीर्थे क्षालयन्ति विबुधानां सम्बन्धः विद्या तथैव साधवः सन्यासिनः योगिनः ऋषयः इति ते सर्वे सत्यतीर्थे सत्यमेव तेषां धर्मः तेषां पालनं सदा सत्यकथनं सत्यमेव तीर्थं तत्र मलिनमनसः मलिनं मनः येषां ते येषां मनः एव मलिनम् अस्ति अशुद्धम् अस्ति तादृशाः गंगातीर्थे अत एव सर्वे गत्वा गंगास्नानं करणीयम् अस्माभिः बहु पापं कृतम् अथवा मलिनं मनः स्यात् अन्यत् किमपि स्यात् गंगा स्नानं पुण्यकरमिति गंगा स्नानं तुंगापानं गंगातीर्थे मलिनमनसः पातकं क्षालयन्ति गंगा पवित्रस्थाने इत्यर्थः अतः तीर्थयात्रां कुर्वन्ति गंगातीर्थे मलिनमनसः मनसः जनाः इत्यर्थः मनसः जनाः योगिनः ध्यानतीर्थे योगिनः अत्र साधवः किञ्चित् सदृशमस्ति किन्तु किञ्चित् भिन्नरूपेण दत्तमस्ति ते ध्यानं कुर्वन्ति तेषां ध्यानमेव तीर्थं ध्यानं कृत्वा कृत्वा पुण्यं सम्पादयन्ति पातकस्य नाशः भवति अथवा पातकम् अपगतं भवति योगिनः ध्यानतीर्थे धारातीर्थे धरणिपतयः धरणेः पतिः कः सः राजा अस्ति अतः राजानः अथवा महाराजाः धरणिपतयः धारातीर्थे तेषां तीर्थं नाम भूमिपालनं वसुधारक्षणम् एव महाराजस्य कर्तव्यम् अतः तदेव तस्य तीर्थं धारा एव तीर्थं तत्र धरणिपतयः राजानः पातकं क्षालयन्ति दानतीर्थे धनाढ्याः धनाढ्याः धनेन आढ्यः आढ्यः इत्युक्ते धनी सः धनेन सह श्रीमान् जातः सः आढ्यः आढ्यः इत्युक्ते धनिकः इति पर्यायपदम् आढ्यः धनिकः धनाढ्याः धनेन आढ्यः धनिकः यः अस्ति ये सन्ति ते दानं कुर्वन्ति स्वपाप निवारणाय ते दानं कुर्वन्ति दानमपि एकं पुण्यं कार्यमिति अतः दानमेव तीर्थं दानमेव पुण्यं दानतीर्थे क्षालयन्ति एवं च कुलयुवतयः इत्युक्ते सत्कुले उत्तमकुले जाताः
स्त्रियः युवतयः इत्यर्थः महिलाः ते लज्जातीर्थे तेषां तासां महिलाः युवतयः अतः तासां लज्जा एव तीर्थं नाम पुण्यं निर्लज्जाः भवन्ति चेत् सत्कुले न भवति तद् अतः अत्र कुलयुवतयः इत्युक्ते सत्कुलप्रसूताः इत्येव अर्थः ताः लज्जातीर्थे पातकं क्षालयन्ते पुनरपि एकवारं कथयामि विबुधाः जगति विद्यातीर्थे साधवः सत्यतीर्थे मलिनमनसः गंगातीर्थे योगिनः ध्यानतीर्थे धरणिपतयः धारातीर्थे धनाढ्याः दानतीर्थे कुलयुवतयः लज्जातीर्थे स्वस्य पातकं क्षालयन्ते भावार्थं पश्यामः प्रपञ्चे जगति इति अस्ति प्रपञ्चे विद्वांसः विद्यातीर्थे स्वस्य पापं क्षालयन्ति साधवः सज्जनाः सत्यतीर्थे क्षालयन्ति सदा सत्यमेव भाषमाणाः सत्येन एव पूताः भवन्ति पूताः इत्युक्ते पवित्राः पूतम् इत्यर्थः पवित्रं पावनं पूताः भवन्ति मलिनमनस्काः गंगायां स्नानकरणपूर्वकं स्वपापं क्षालयन्ति तपस्विनः ध्यानेन स्वस्य पापात् मुक्ताः भवन्ति योगिनः इति अस्ति योगिनः ध्यानतीर्थे इति राजानः पृथ्वीतीर्थे अत्र धारातीर्थे धरणीपतयो इति अस्ति पृथ्वीतीर्थे पापविमोचनं प्राप्नुवन्ति धनिकाः निर्धनेभ्यः दानेन अथवा दानकरणेन आत्मानं शुद्धीकुर्वन्ति सत्कुले जाताः युवतयः लज्जया पूताः भवन्ति पूताः इत्युक्ते पवित्राः भवन्ति इति अस्य श्लोकस्य तात्पर्यम् अग्रे गच्छामः ह्यः एव उक्तः अयं श्लोकः बहु प्रसिद्धः अस्ति अत्र अस्ति इति स्मरणे न आसीत् एतद् प्रायः अहं चिन्तयामि अत्र इदानीं 69 जनाः दृश्यन्ते 69 प्रायः अहं चिन्तयामि अयं श्लोकः सर्वैः ज्ञातः अस्ति इति कदाचित् केनापि सामान्यतः अस्माकं विद्यालये प्रार्थना श्लोकः भवति स्म सर्वैः अयं श्लोकः सुभाषितं पठितं स्यात् इति भावयामि अतः सर्वेपि तस्य अर्थमपि जानीयुः तथापि अत्र एकवारं पुनरपि पुनस्मरणं कुर्मः विद्यानामनरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं विद्या भोगकरी यशस्सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो युदेशगमने विद्या परं दैवतं विद्या राजसु पूजिता न तु धनं विद्याविहीनः पशुः तत्र तृतीय पंक्तौ विद्या परं दैवतं विद्या परा देवता इत्यपि कुत्रचित् पाठान्तरमस्ति अर्थः समानः छन्दोभङ्गः तु नास्ति विद्या नाम नरस्य रूपमधिकं यः एव उक्तमासीत् विद्याविहीनः पशुः इति कस्मिंश्चित् श्लोके आगतं तद्वदेव अत्र नाम विद्यायाः महत्त्वमेव अत्र प्रतिपादितमस्ति विद्या नाम नरस्य रूपम् अधिकं प्रच्छन्नगुप्तं धनं विद्यायाः एकैक रूपम् अत्र दर्शितं विद्या किं किं करोति विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या परं दैवतं विद्या राजसु पूजिता पूज्यते इत्यपि कुत्रचित् भवति विद्या राजसु पूज्यते इति पूजिता पाठान्तरं न तु धनं विद्याविहीनः पशुः पदविभागः कृतः अस्ति अत्र कोऽपि विशेषः नास्ति अत्र कठिनपदार्थं पश्यामः प्रच्छन्नम् इत्युक्ते गुप्तम् आच्छादितम् इति वक्तुं शक्यते कस्यचित् केवलं बाह्य शरीरस्य दर्शनेन
तस्य विद्या अस्ति वा अथवा अस्ति चेत् कियती विद्या अस्ति, कियान् विद्यावान् अस्ति, कियती बुद्धिमत्ता अस्ति इति वयम् अवगन्तुं न शक्नुमः। यथा वयम् अष्टावक्रस्य कथामपि पठितवन्तः। एवं प्रच्छन्नं गुप्तरूपेण तिष्ठति, अपि च केनापि अपहर्तुमपि न शक्यते। विद्यायाः महत्वपूर्ण अंशेषु सोऽपि एकः। तत्र कश्चन श्लोकः भवति, किञ्चन सुभाषितं, न चोरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी, व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधनप्रधानम् इति। तत्र एवं तद् सर्वधनेषु अत्यन्तं प्रधानं विद्याधनम् इति। एवम् अस्तु, केनापि अपहर्तुं न शक्यम् इति। गुप्तं, प्रच्छन्नं गुप्तं। भोगाः इत्यत्र विद्या भोगकरी इति अस्ति। भोगः इत्युक्ते वयं यद् एन्जाय् कुर्मः, जीवनं, लैफ्, किमपि पश्यामः, किमपि शृणुमः, किमपि खादामः, कुत्रचित् मित्रैः सह सल्लापं कुर्मः, कुत्रचित् प्रवासं गच्छामः। एवं एतत् सर्वमपि भोगाः एव। यत् कर्तुम् इष्यते, द्रष्टुम् इष्यते, श्रोतुम् इष्यते, खादितुम् इष्यते, एतत् सर्वमपि। अतः अत्र भोगाः इत्यत्र स्रक्चन्दनवनितादयः भोगपदार्थाः इति मया अर्थः लिखितः वर्तते। एतत् सर्वम् उपभुज्यते। स्रक् इत्युक्ते न ज्ञायेत कदाचित्। स्रक् चन्दनवनितादयः इति सामान्यतः ग्रन्थेषु भवति। स्रक् इत्युक्ते माला, माला भवति। चन्दनं वयं जानीमः, वनिता स्त्री, वनिता सहवासः, एतत् सर्वमपि भोगाः इत्यत्र अन्तर्भवति। तदर्थं तथा भोगः इत्युक्ते पुनः किम् इति प्रश्ने कृते एतत् सर्वमपि भोग्यवस्तूनि। उदाहरणार्थं गृहे एव एकम् उत्तमं बृहत् दूरदर्शनं भवति, वयं तद् महा सिनेमा थियेटर् इव तथा द्रष्टुम् इच्छामः। एतदपि एकं मनसः आनन्दजनकं, सर्वं भोगवस्तूनि एव, सर्वं सुखसाधनानि। इदानीं तु अस्मिन् काले सर्वम् इन्स्टण्ट्, सर्वं हस्तलभ्यं स्यात्, तथा सर्वं तादृशवस्तूनि। यशः कीर्तिः, यशः यशसि यशांसि इति नपुंसकलिङ्गपदं बहुवारम् आगतम्। एतद् विदेशगमने, परदेशयात्रायाम् इति। इदानीं तु विदेशगमनम् अत्यन्तं सरलमस्ति। प्राचीनकाले वस्तुतः बहु महत् कष्टमासीत्। इदानीम् अतः यदा कदापि, प्राचीनकाले वा भवतु अधुनातनकाले वा भवतु, परदेशयात्रायां विद्या उपयुक्ता भवति इति। विदेशगमने परम् उत्कृष्टं, तत्र विद्या परं दैवतम् इति। परम् इत्यस्य उत्कृष्टं, श्रेष्ठं, भिन्नभिन्नसन्दर्भेषु परम् इत्यस्य अर्थः आगतः। परः इत्युक्ते अन्यः इति अर्थः अस्ति, परः इत्युक्ते शत्रुः इति अर्थः अस्ति, परः इत्युक्ते श्रेष्ठम् इति। अत्र श्रेष्ठम्, उत्कृष्टम् इति। पूजिता, आद्रियते, विद्याराजसु पूजिता इति। प्राचीनकाले वयं कथां जानीमः। सामान्यतः संस्कृतविद्वांसः इत्युक्ते राजाश्रयः आसीत्। महाराजस्य सकाशं गत्वा कश्चन विद्वान् कतिचन श्लोकान् संस्कृतेन वदति चेत् सः बहूनि नाणकानि तावत् प्रभूतं धनं प्राप्नोति स्म। तथा संस्कृतस्य राजाश्रयः आसीत्। तस्य बहु मान्यं गौरवं भवति स्म इति तत्। अतः राजसु पूजिता, विद्याविहीनः, विद्यया विरहितः इति अर्थः। इतोपि अन्य पदानाम् अस्ति चेत् पश्यामः। अन्वयम्, विद्यानाम, विद्यानाम विद्या इत्युक्ते किञ्चन ज्ञानमयं वस्तु इति वक्तुं शक्यते। विद्या इत्युक्ते किञ्चन किम् इति। विद्या नाम किम् इति वयं वक्तुं शक्नुमः इत्युक्ते विद्या नाम अस्माकं सा ज्ञानं ददाति, तथा वक्तुं शक्यते। विद्या तत् किं भवति? नरस्य अधिकं रूपं। विद्या नाम नरस्य अधिकं रूपं। विद्या इति, विद्या इत्यस्य पुनः वयं अधिकम् अर्थं विवरीतुं न शक्नुमः। विद्या इति किञ्चन प्रसिद्धं ज्ञानमयं वस्तु इति वक्तुं शक्यते। तत्र ज्ञानम् अस्ति,
तद् किं भवति मनुष्यस्य अत्यन्तं श्रेष्ठं स्वरूपम् अतः विद्या नाम नरस्य अधिकं रूपं नाम अत्यन्त मनुष्यस्य श्रेष्ठं स्वरूपम् इति यदि विद्या अस्ति तर्हि एव सः शोभते बहुवारम् आगतम् अतः नरस्य नाम मनुष्यस्य विद्या अधिकं रूपं श्रेष्ठं स्वरूपं तेनैव तस्य एक मनुष्यत्वं भवति प्रच्छन्नगुप्तम् एवं बहूनि विशेषणानि सन्ति प्रच्छन्नगुप्तं धनं मनुष्यस्य अधिकं रूपं नरस्य रूपम् अधिकम् इति एकं द्वितीयं प्रच्छन्नगुप्तं धनम् अस्ति इति अध्यायः तस्य धनं साक्षात् धनत्वेन विद्या अस्ति चेत् सः किमपि कामपि वृत्तिम् आश्रित्य धनं सम्पादयितुं शक्नोति इत्येव अतः प्रच्छन्नगुप्तम् आच्छादितं गुप्तरूपेण स्थितं धनमेव विद्या द्वितीयं विद्या भोगकरी तदेव अत्र सः भोगाः इति विषयाः आगताः विद्या भोगकरी नाम विद्यया सह बहु विषयान् ज्ञातुं शक्नोति विविधान् विषयान् अनुभोक्तुं शक्नोति इदानीम् उदाहरणार्थम् अस्माकं हस्ते अस्माकं विद्या अस्ति कीदृशी वा विद्या भवतु अस्माकं हस्ते मोबैल् अस्ति जङ्गमदूरवाणी इति कथयामः यतः जङ्गमं स्थिरं न इदानीं कदाचित् भोजनं वा त्यजेम किन्तु दूरवाणीं न त्यजेम तथा अस्माकं तद् किञ्चित् मोहं जनयति तत्र किमपि न्यूस् आगच्छति अन्यत् किमपि आगच्छति जनाः रील्स् पश्यन्ति एवं बहुविधं भवति एतत् सर्वमपि एतदपि इदानीं यद्यपि अत्यावश्यकमस्ति परस्परं संवहनार्थम् अन्यैः सह सम्भाषणार्थं किन्तु किञ्चन भोगवस्तु इत्येव वयं गणयितुं शक्नुमः तद् बहु आनन्दं जनयति तत्र गेम्स् अपि भवन्ति बालाः क्रीडन्ति बालाः किं प्रौढाः अपि क्रीडन्ति एवं क्रीडाः भवन्ति दूरवाण्यामपि एवं उदाहरणार्थमेव उक्तं मया विद्या भोगकरी नाम एतत् सर्वम् अस्ति चेत् बहु अत्र अन्वेष्टुं शक्नुमः तत्र वयं किं किं लभ्यते किं किम् अस्ति विद्या भोगकरी यशः सुखकरी यशः अपि ददाति सुखमपि ददाति विद्यया सः यशः प्राप्नोति कथमिति वयं जानीमः सुखं च ददाति सुखं करोति विद्या विद्या गुरूणां गुरुः किन्तु विद्यायाः सम्यक् सदुपयोगः करणीयः विद्या अस्ति चेदपि वयं विद्याविहीनाः इव न व्यवहरेम न व्यवहर्तव्यम् इति अस्तु विद्या गुरूणां गुरुः गुरूणां गुरवः बहवः स्युः तेषां कृतेपि गुरुः भवति विद्या विद्या गुरूणां सर्वोत्कृष्टस्थाने विद्या स्थाप्यते गुरूणां गुरुः विद्या बन्धुजनः सः अस्माकं रिलेटिव्स् इव बन्धुजनत्वेन सः कार्यं करोति सा कार्यं करोति तद्वत् व्यवहरति विद्या बन्धुजनः विदेशगमने विद्या बन्धुजनः विदेशगमने इति तात्पर्यं विदेशगमने विद्या बन्धुजनः विद्या परं दैवतं विद्या अत्यन्त श्रेष्ठम् उत्कृष्ट देवः एव दैवतमेव सरस्वती एव परं दैवतं विद्या राजसु पूज्यते अथवा पूजिता राजसु राजन् शब्दस्य राजा राजानौ राजानः इत्यस्य सप्तमी विभक्ति बहुवचनं राजसु राजसु विद्या पूजिता गौरवार्हा भवति तत्र मान्यतां प्राप्नोति इति तात्पर्यं तत्र राजसु पूजिता न तु धनं राजसु विद्या पूजिता न तु धनं विद्या एव पूज्यते न धनं पूज्यते इति तत्र न पूजिता इति अत्र अन्वयः राजसु विद्या पूजिता न तु धनम् अतः अन्तिम वाक्यं विद्याविहीनः विद्यारहितः पशुः मृगः इति अत्र तात्पर्यम् अस्य भावार्थं पठामः विद्या इति प्रसिद्धं ज्ञानमयं वस्तु
मनुष्यस्य अत्यन्तं श्रेष्ठं स्वरूपं विद्यानाम नरस्य रूपम् अधिकम् इत्यस्य। तथा सुरक्षितं द्रव्यं, द्रव्यं नाम इदानीं किमपि आभरणं स्यात्, भूमिः स्यात्, वस्त्रं स्यात्, धनं स्यात्, एतत् सर्वमपि द्रव्यम् इति गण्यते। तथा सुरक्षितम्, अस्माकम् अस्ति धनम् अस्ति चेत्, आभरणम् अस्ति चेत् कुत्रचित् चौर्यं भवितुम् अर्हति, किन्तु विद्यायाः चौर्यं न भवति। अपि च यदि दीयते विद्या तर्हि वर्धते एव। तद् अत एव व्यये कृते वर्धते एव नित्यं विद्याधनं सर्वधनप्रधानम् इति उक्तम्। विद्या द्रव्यं, सुरक्षितं द्रव्यं, यथा लाकर् मध्ये स्थापितमिव तत्। विद्या सृक्चन्दन वनितादि भोगपदार्थान् सम्पादयति, विद्यया एतत् सर्वं सम्पादयितुं शक्यते। यशः आनन्दञ्च वितनोति, यशः सुखकरी इति अस्ति। कीर्तिं सन्तोषं च विस्तारयति, वितनोति इत्युक्ते अधिकं करोति। विद्या गुरूणां गुरुः, अपि च विद्या श्रेष्ठानां गुरूणां गुरुः एव भवति। विद्या विदेशयात्रायां बन्धुजनः भवति, तादृशी विद्या, एतादृशी विद्या पूर्वोक्तरूपेण इत्यर्थ। उत्कृष्टा देवता, श्रेष्ठा देवता, उत्कृष्टम् इत्युक्ते श्रेष्ठं देवता अस्ति। राज्ञां मध्ये विद्यायाः आदरः भवति, न तु धनस्य, धनस्य आदरः न भवति, विद्यायाः एव आदरः भवति। पूर्वोक्तानां विषयाणां वा, अत्र पूर्वं ये विषयाः उक्ताः तस्य न इत्यर्थः। तस्मात् अतः विद्यया विरहितः पशुसमानः एव। विद्या एतत् सर्वं करोति। पूर्वमपि कश्चन श्लोकः प्रायः अत्रैव आगतः इति चिन्तयामि। लक्ष्मीं तनोति इति किमपि आसीत्। किं किं न साधयति कल्पलतेव विद्या इति आसीत् इति स्मरामि, अत्रैव आगतं स्यात्। अस्तु, तस्मात् विद्यया विरहितः पशुसमानः एव। नाम विद्या अत्यन्तम् आवश्यकी। विद्यया विना नरः न शोभते इति तात्पर्यम्। इति 83तम श्लोकः अवसितः। अवसितः इत्युक्ते समाप्तः। विद्याविहीनः पशुः। अग्रिम श्लोकं गच्छामः। अत्रापि पुनः विद्याविषये अपि अस्ति, अन्यदपि अस्ति। सर्वत्र कुत्रचित् विद्यायाः सम्पर्कः भवत्येव। 84तमः श्लोकः। विद्यामित्रं प्रवासेषु मातामित्रं गृहेषु च, व्याधितस्यौषधं मित्रं धर्मो मित्रं मृतस्य च। विद्यामित्रं प्रवासेषु माता मित्रं गृहेषु च, व्याधितस्य औषधं। पदविभागः। व्याधितस्य औषधं, व्याधितस्य औषधं मित्रं धर्मः मित्रं मृतस्य च। पदविभागः कृतः एव अस्ति। व्याधितस्य औषधं, तत्र केवलं पदविभागः। विद्या मित्रं प्रवासेषु माता मित्रं गृहेषु च, व्याधितस्य औषधं मित्रं धर्मः मित्रं मृतस्य च। कठिनपदार्थः। प्रवासेषु, प्रवासः इत्युक्ते यात्रा, प्रयाणम् इति। यात्रासु, यात्रा इति स्त्रीलिङ्गं, प्रवासः पुल्लिङ्गं, प्रयाणं नपुंसकलिङ्गं। व्याधितस्य, रोगपीडितस्य इत्यर्थः। व्याधितस्य रोगपीडितस्य। धर्मः पुण्यकार्यम्। अत्र अन्वयः। प्रवासेषु विद्या मित्रं भवति इति अध्याहारः करणीयः। कुत्र कुत्र के मित्राणि भवन्ति अस्माकं? प्रवासे विद्या एव मित्रं भवति। विद्या अस्ति चेत्, अस्माकं नालेज् ज्ञानम् अस्ति चेदेव वयं यत्किमपि कुर्मः, गच्छामः, तत्र सम्भाषणं कुर्मः, किमपि आहारं स्वीकुर्मः, कुत्रचित् वसतिं कुर्मः, भिन्न भाषास्थाने अपि वयं
कथचित् व्यवहर्तुं शक्नुमः। अत एव प्रवासेषु विद्या मित्रं भवति। प्रवासेषु विद्या मित्रं, प्रयाणे विद्या मित्रं भवति। गृहे माता एव मित्रम्। अस्माकं माता अत्यन्तम् आत्मीया भवति, अतः मातुः सकाशे वयं सर्वं कथयामः, अत्यन्तं मैत्री भवति। माता एव गृहे मित्रम्। व्याधितस्य यः रोगपीडितः अस्ति, व्याधियुक्तः यः अस्ति, तस्य व्याधितस्य औषधं मित्रं भवति। तस्य इदानीं यः रोगपीडितः अस्ति, प्रथमं तस्य चिकित्सा अपेक्षिता, औषधम् अपेक्षितं। तस्मिन् समये तस्य मित्रं किम् इत्युक्ते औषधमेव। यदि औषधं सम्यक् प्राप्नोति सः, तर्हि सः स्वस्थः भविष्यति, रोगमुक्तः भविष्यति। अतः व्याधितस्य औषधं मित्रं, धर्मः मित्रं मृतस्य च। यः मृतः अस्ति, यः इह न जीवति, तस्य सः जीवितकाले किं किं पुण्यकार्याणि तेन कृतानि इति। अतः तद् धर्मः, तदर्थमेव अत्र पुण्यकार्यम् इति लिखितमस्ति। तदेव तस्य मित्रतां याति। यदि सः पुण्यकार्यं कृतवान् अस्ति, तद् पुण्यं तं रक्षति, नरकात् वा पापात् वा एवं रक्षति। अतः मृतस्य धर्मः मित्रम्। विद्यामित्रं प्रवासेषु, नाम प्रवासेषु विद्यामित्रं, गृहेषु मातामित्रं, व्याधितस्य औषधं मित्रं, मृतस्य धर्मः मित्रं भवति इति अन्वयः। भावार्थः, प्रयाणे विद्या मित्रं भवति, गृहे माता एव मित्रं, मातुः सकाशे एव अत्यन्तम् आत्मीयता भवति। रोगग्रस्तस्य औषधमेव मित्रं, रोगपीडितस्य आदौ औषधोपचारः एव आवश्यकः भवति। मृतस्य पुण्यकार्याणि मित्रवत् आवहन्ति, कुर्वन्ति, आचरन्ति इत्यर्थः। जीवितावधौ कृतानि पुण्यकार्याणि एव मृतस्य मित्राणि भवन्ति। मरणानन्तरं किम् अन्यः कोऽपि मनुष्यः कुत्र तत्र तस्य मित्रं भवति? तस्य मरणानन्तरं मित्रं नाम तेन पूर्वं, मृतितः पूर्वं, मरणात् पूर्वं यानि पुण्यकार्याणि सम्पादितानि तानि एव तस्य मित्राणि भवन्ति इति तस्य अर्थः। अग्रिमश्लोकं गच्छामः। लघुश्लोकः अस्ति। अयमपि विद्वत्तायाः विषये अस्ति। अत्र विद्वत्त्वं च नृपत्वं च नैव तुल्यं कदाचन, स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। विद्वत्त्वं च पदविभागः। अत्र विद्वत्त्वं च नृपत्वं च न एव, नैव, न एव तुल्यं, तुल्यम् इत्युक्ते समानं, कदाचन स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते। सरलः अर्थः, अतः किमपि बहु न लिखितम् अत्र। पूज्यते इत्युक्ते गौरवं प्राप्नोति सः, गौरवान्वितः भवति। तुल्यं समानम्। अन्वयः विद्वत्त्वं च नृपत्वं च। यः विद्वान् अस्ति तस्य भावः विद्वत्त्वं, विदुषः भावः विद्वत्त्वं, विद्वत्तायाः इत्यपि वक्तुं शक्यते। नृपस्य भावः नृपत्वं, राजा यः अस्ति तस्य नृपत्वम्। एतत् कदापि समानं न भवति। अतः विद्वत्त्वं च नृपत्वं च न एव कदाचन तुल्यम्, अथवा कदाचन तुल्यं न एव, कदापि समानं न एव। विदुषि पंडिते विद्वत्ता अस्ति, नृपे नृपत्वम् अस्ति, किन्तु उभयमपि समानं न। राजा केवलं स्वदेशे पूज्यते। स्वदेशे इत्युक्ते अत्र एवं देशः इत्युक्ते तस्य प्रदेशः इत्यर्थः। देशः इत्युक्ते भारतदेशः, अमेरिकादेशः एवं न, तस्य प्रदेशः इत्यर्थः। स्वदेशे राजा स्वदेशे केवलं पूज्यते, परं किन्तु विद्वान् सर्वत्र पूज्यते। यदि तस्य विद्या अस्ति, विद्यायाः महत्त्वम् इदानीमेव अस्माभिः पठितं, सः सर्वत्र
गौरवं प्राप्नोति। पूज्यते इत्युक्ते गौरवं प्राप्नोति इत्यर्थः। अतः स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। अतः राज्ञः अपेक्षया अपि, महाराजस्य अपेक्षया, यद्यपि महाराजः महान्, तस्य समीपे बहु धनमस्ति, देशमेव सः शास्ति, किन्तु विद्वान् सः विद्यावान् अस्ति। अतः महाराजस्य अपेक्षया अपि, राज्ञः अपेक्षया अपि विद्वान् एव श्रेष्ठः इति अयं श्लोकः निरूपयति। विद्वत्वं च नृपत्वं च नैव तुल्यं कदाचन, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। अयमेव श्लोकः भिन्नप्रकारेणापि अस्माभिः पठितः पूर्वं बाल्यकाले। स्वगृहे पूज्यते मूर्खः, स्वग्रामे पूज्यते नरः, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते इति एवमपि श्लोकः पठितः आसीत्। स्वगृहे पूज्यते मूर्खः, स्वग्रामे पूज्यते नरः, स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते इति सः श्लोकः आसीत्। अत्र तु एवमस्ति, विद्वत्वं च नृपत्वं च नैव तुल्यं कदाचन, न एव तुल्यं, न एव समानं, कदापि कदापि समानं न भवति। स्वदेशे राजा पूज्यते, विद्वान् सर्वत्र पूज्यते। अतः यः विद्यावान् अस्ति तस्य सर्वत्र गौरवं स्वयं आयाति। तदर्थं विद्या अत्यन्तं श्रेष्ठा, विद्यार्जनं कर्तव्यम् इति तात्पर्यम्। भावार्थः विदुषः महाराजस्य च, विद्वान् इत्यस्य षष्ठी विभक्ति एकवचनं। विद्वान् विद्वांसौ, विद्वांसः विद्वांसं, विद्वांसौ, विदुषः विदुषा, विद्वद्भ्यां विद्वद्भिः, विदुषे विद्वद्भ्यां विद्वद्भ्यः, एवं सप्तविभक्तिषु चलन्ति रूपाणि। विदुषः इति षष्ठी विभक्ति एकवचनं। सकारान्तः पुल्लिङ्गः विद्वस् शब्दः, विद्वान् विद्वांसौ विद्वांसः। एवं महाराजस्य च कदापि साम्यं भवितुं न अर्हति, न शक्यते। साम्यम् इत्युक्ते तत्र ईक्वल् इति यद् वदामः, समानता, तद् न भवति। यतः महाराजः स्वराज्ये एव गौरवं प्राप्नोति, किन्तु पण्डितः स्वज्ञानेन सर्वत्र गौरवान्वितः भवति, गौरवेण युक्तः भवति, सर्वत्र सः मानं गौरवं च प्राप्नोति। अतः विद्वान् श्रेष्ठः, विद्यायाः महत्त्वम् अत्र निरूपितं वर्तते। अद्यतन अस्माकं पञ्चश्लोकानां पठनं समाप्तं। केऽपि किमपि प्रष्टुम् इच्छन्ति चेत् प्रष्टुम् अर्हन्ति। पूर्णिमा भगिनी, पूर्णिमा संवस्, पूर्णिमा संवस्, संवस् किं न जानामि। नमो नमः। हाँ, भवती लिखितवती भोगाः इत्युक्ते स्रक् चन्दन वनिता इत्यादि। इतोपि बहु सन्ति, किञ्चन उदाहरणार्थं लिखितं। किमपि तत्र भोगः इत्युक्ते किम् इति पृच्छति। स्रक् इत्युक्ते स्रक् इत्युक्ते माला, माला वेदिकायां मालाम् अर्पयन्ति खलु, वेदिका स्टेज् मध्ये यदा सम्माननं क्रियते माला भवति, स्रक्। स्रक् स्रजौ स्रजः, माला। धन्यवादः महोदय। चन्दनम् इत्युक्ते प्राचीनकाले चन्दनं लिम्पन्ति स्म, इदानीं सर्वं पर्फ्यूम् किमपि किमपि भवति आधुनिककाले। वयं यदा बहिः गच्छामः अस्माकं सुगन्धः जनानां मध्ये भवतु, तत् सर्वं भोगवस्तूनि एव। नमो नमः, धन्यवादः। धन्यवादः। अन्यः कोऽपि अस्ति वा? नमस्ते आचार्य। नमस्ते महोदय। अद्य अस्माभिः पठिते प्रथमश्लोके 81 जलायते, कुल्यायते इत्यादि पदानि दृश्यन्ति। तत्र क्यङ् प्रत्ययः एव। भवते एकवारं प्रेषितवती आसं। तदेव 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 तद् कुत्रचित् अस्माभिः अत्र संस्थानस्य दीक्षा पाठ्यक्रमे
तद् सः अंशः लिखितः आसीत्। अहमपि तस्मिन् आसं वर्क्शाप् मध्ये, अतः एव तत् स्मृतं मया, भवते प्रेषितवती आसम्। अत्र पुनः अन्येषां कृते न ज्ञायते इति, भवान् कदाचित् प्रत्ययं जानाति इत्यतः प्रेषितम् आसीत्। स एव गरुडायते इति, पूर्वं गरुडायते इति आगतम् आसीत्, तदा भवान् पृष्टवान् आसीत्। आमामाम्। तदेव अर्थः तु जलं जलं इव इव भवति, इव जल भवति, इव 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 भवति इत्येव। अस्तु आचार्य। अनन्तरं किन्तु वयं पापिनः, वयं गच्छामः चेत् तथा न भवति तद् समुद्रः। कुल्या इव न भवति, वयं नराः यद् वसुदेवस्य कथा इव न भवति, कलियुगम् एतत्, कलिकालः। अस्तु, अन्य कोऽपि नास्ति चेत् समापयामः भगिनि। नमो नमः। उद्गच्छति इति शब्दस्य अर्थः किम् अस्ति? का अस्ति भवती? पाञ्चाली। पाञ्चाली? उद्गच्छति इत्युक्ते उपरि गच्छ। कुत्र अस्ति तद्? कुत्र आसीत्? प्रथमश्लोके भवती उद्गच्छति इति शब्दस्य प्रयोगः कृतवती वा? सरलम् एकम् उदाहरणं वदामि। उद्गच्छति इत्युक्ते उपरि गच्छति इत्यर्थः। कदाचित् कोऽपि किमपि उक्तवान्, एकम् उदाहरणं वदामि। भिन्न भिन्न सन्दर्भे एवं भवति। बहु किमपि दुःखस्य विषयः अस्ति, वक्तुं न शक्नोति, दुःखम् उद्गच्छति, उपरि आगच्छति, अत्र कण्ठे तिष्ठति। एकम् उदाहरणं, वयं पाकशालायां चुल्ली उपरि, स्टौ उपरि क्षीरम् उष्णीकर्तुं स्थापयामः, तद् उद्गच्छति। गृहप्रवेशसमये क्षीरम् उद्गमयामः, समृद्धिसङ्केतः, उद्गच्छति, उपरि गच्छति, एवम् अर्थः उद्गच्छति इत्युक्ते। धारातीर्थे इति शब्दस्य धारा इत्युक्ते भूमि। धारा मीन्स् धरा मीन्स् पृथ्वी। आमामां, पृथ्वी, पृथ्वी। यतः पृथ्वी पालकः एव सः राजा अस्ति, अतः भूमिपालनं नाम माता एव, मातुः पालनं, तदेव तस्य तीर्थं, पुण्यस्थानं तस्य राज्ञः, महाराजस्य इत्यर्थः। धन्यवादः। धन्यवादः। अस्तु, तर्हि मिलामः भगिनि। अस्तु भगिनि, धन्यवादः सर्वेभ्यः। धन्यवादः। धन्यवादः।